श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। गणनाथ सरस्वतीरविशुक्रबृहस्पतीन् पञ्चैतान् संस्मरन् नित्यं वेदवाणीं प्रवर्तयेत्। हरिः ॐ। हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते माङ्कस्मै देवायः विखाभिधेम उपयाम गृहीतोऽसि प्रजापतये त्वा जुष्टं गृह्णाम्येखतेजो निः सूर्यस्ते महिमा जस्ते हंसं वत्सरे महिमा संबभूव जस्ते वाया वन्तरिक्षे महिमा संबभूव जस्ते दिवि सूर्ये महिमा संबभूव तस्मै ते महिम्ने प्रजापतये स्वाहा। देवेभ्यः जः प्राणतो निमिखतो महित्वैक इतराजा जगतो बभूव ज ईशे अस्यत विपादश्चातुकपादः कस्मै देवा यः विखाभिधेम उपयाम गृहीतोऽसि प्रजापतये त्वा जुष्टं गृह्णाम्येखतेजो निश्चन्द्रमास्ते महिमा जस्ते रात्रौ संवत्सरे महिमा संबभूव जस्ते पृथिव्यामग्नौ महिमा संबभूव जस्ते नक्षत्रे खुचन्द्रमसि महिमा संबभूव तस्मै ते महिम्ने प्रजापतये देवेभ्यः स्वाहा। जुञ्जन्ति प्रथनमरुखं चरन्तं परितस्थुखः रोचन्ते रोचनादिवि जुञ्जन्त्यस्य काम्या हरिविपक्षसारथे शोणादृष्णून्रेवाहसा जद्वातो अपो अगनिगणप्रियामिन्द्रस्य तन्वम्मा एतद्गुस्तोतरणेन पथा पुनर्शवमावर्तयासि नः बसवस्त्वां जन्तु गायत्रेण छन्दसा रुद्रास्त्वां जन्तु त्रैष्टुभे न छन्दसा द्वितीयास्त्वां जन्तु जागतेन छन्दसा भूर्भुवः स्वर्लाजीन्छाचीन्यव्ये गव्य एतदन्नमत्तदेव एतदन्नमध्यप्रजापते कः स्विदेकाकी चरति कः सुविज्जायते पुनः किग्गुसविद्धेमस्य भेखजं किं वा वपनं महत सूर्य एकाकी चरति चन्द्रमा जायते पुनः अग्निरेहिमस्य भेखजं भूमिरावपनं महत कास्विदासीत् पूर्वचित्तिः कुस्विदासीत् बृहद्वयः कास्विदासीत् पिलीला कास्विदासीत् पिशङ्गिला द्यौरासीत् पूर्वचित्तिर्षव आसीत् बृहद्वयः अविरासीत् पिलीला रात्रिरासीत् पिशङ्गिला वायुष्टवापचतैरावतवसितग्रीवश्चागैर्न्यगरोधश्चमसैः शल्मद्रप्रथिया एकस्य राथ्यो बरेखापडभिश्चतुर्भिरे दगन् ब्रह्मा कृष्णश्च नो वतो नमोऽग्नये सद्घोषितोऽर्ष्मिणा रथः सद्घोषितोऽर्ष्मिणा
हयः सगुंषितो अप्स्वप्सुजा ब्रह्मा सोम पुरोगवः स्वयं पाज्युस्तन्वं कल्पयसवस्वयं जाजसवस्वयं जुगसव महिमा तेन्येन न सन्नशे न वा उ एतन्म्रियसे नार्खियसि दे वाउ इदेखि पथिभिः सुगेभिः जतरा सते सुकृतो जतरा ते जयुस्तत्रत्वा देवः सविता दधातु अग्निः पशुरासीत्तेना यजन्त स एतन्लोकमजयद्यस्मिन्नग्निः स ते लोको भविष्यति तञ्जेक्ष्यसि पिबैता अपः आयुः पशुरासीत्तेना यजन्त स एतन्लोकमजयद्यस्मिन्वायुः स ते लोको भविष्यति तञ्जेक्ष्यसि पिबैता अपः सूर्यः पशुरासीत्तेना यजन्त स एतन्लोकमजयद्यस्मिन् सूर्यः स ते लोको भविष्यति तञ्जेक्ष्यसि पिबैता अपः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिकेऽम्बालिके न मानयति कश्चन सस्य शवकः सुभद्रिकां कां पीलवासिनीम् गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् ता उभौ चतुरः पदः सम्प्रसारय वस्वर्गे लोके प्रोर्णुवाथां प्रेखाब्बाजीरेतोधा रेतो दधातु उत्सख्या अवगुदन्धे हि समञ्जिञ्चारया ब्रेखन्न जस्त्रीणाञ्जीवभोजनः जकासकौशकुन्तिका हलगिति पञ्चति आहन्ति गभे पशो निगलगलीति धारका जकोशकौशकुन्तक आहलगिति पञ्चति विवक्षत इव ते मुखमध्वर्जो मानस्त्वमभिभाखथाः माता च ते पिता च ते ग्रं वृक्षसि यरोहतः प्रतिलामीति ते पिता गभे मुष्टिमतगुंसयत माता च ते पिता च ते ग्रे वृक्षसि क्रीडतः विवक्षत इव ते मुखं ब्रह्मण्मात्वं पदो बहु ऊर्ध्वा मे नामुच्छ्रापय गिरौ भार्गो हरन्निव अथास्यै मध्यमे धताग्गुंशीते पाते पुनन्निव ऊर्ध्वमे नामुच्छ्रयताद्गिरौ भार्गो हरन्निव अथास्य मध्यमे जतुषीते पाते पुनन्निव जदस्या अग्गुः भेद्याः त्रेधुस्थूलमुपातसत मुखकाविदस्या एजतो गोषफेशकुलाविव जद्देवासो ललामगुं प्रविष्टिमिनमाविखुः सख्नादे दृश्यते नारी सुत्यस्याक्षि भुवो जथा जद्धरिणो जवमत्तिन पुष्टं पशुमन्यते शूद्रा जदर्जजारा न पोखाय धनायति जद्धरिणो जवमत्तिन पुष्टं बहुमन्यते शूद्रो जदर्जायै न पोखमनुमन्यते दधिक्राब्णो अकारिखं जिष्णोर्षवस्य पाजिनः
सुरभिनो मुखाकारत प्रण आयो गुंफितारिखत गायत्री त्रिष्टभुजागतिया सह बृहत्युष्णिहा ककुत्सूचिभिः शम्यन्तु त्वा द्विपदाजाश्च दुःखपदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा महानाम्न्यो रेवत्यो विश्वा आशाः प्रभुवरीः मैघीर्विद्युतो वाचः सूचिभिः शम्यन्तु त्वा नार्जस्ते पत्न्यो लोमभिचिन्वन्तु मनीषया देवानां पत्न्यो दिशः सूचिभिः शम्यन्तु त्वा रजता हरिणीः सीसा जुजोज्जियन्ते कर्मभिः अश्वस्यब्बाजेनस्तवाचि सीमाः शम्यन्तु शम्यन्तिः कुविदङ्गजवमन्तो जवञ्चति यथा दान्त्यनुपूर्वम् भियूय इहे हैखां कृणुहि भोजनानि जे बर्हि खो नम उक्तिं जजन्ति कस्तवाच्यति कस्तवाभिशास्ति कस्ते गात्राणि शम्यति क ऊते शमिता कविः रेतवस्त रेतुथा प्रभशमितारोभिशासतु संवत्सरस्य तेजसा शमीभिः शम्यन्तु त्वा अर्धमासाः परुगुंखिते मासा आच्यन्तु शम्यन्तः अहोरात्राणि मरुतोऽभिलिष्टगो सूदयन्तु ते दैव्या अध्वर्जवस्त्वाच्यन्तु विचशासतु गात्राणि पर्भशस्ते सीमाः कृण्वन्तु शम्यन्तीः द्यौस्ते प्रेतव्यन्तरिक्षं वायुश्छिद्रं प्रेणातु ते सूर्यस्ते नक्षत्रैः सह लोकं कृणोतु साधुया शन्ते परेभ्यो गात्रेभ्यः शमस्तवरेभ्यः शमस्तभ्यो मज्जभ्यः शमवस्तु तन्वै तव कः स्विदेकाकी चरति क स्विज्जायते पुनः किग्गुस्विद्धेमस्य भेखजं किं वावपनं महत सूर्य एकाकी चरति चन्द्रमा जायते पुनः अग्निर्हिमस्य भेखजं भूमिरावपनं महत किग्गुस्वित्सूर्यसमञ्ज्योतिः किग्गुं समुद्रसमग्गुंसरः किग्गुस्वित्पृथिव्यै बर्हियः कस्य मात्रा न विद्यते ब्रह्मसूर्यसमञ्ज्योतिर्द्यौः समुद्रसमग्गुंसरः इन्द्रः पृथिव्यै बर्हियान् गोस्तु मात्रा न विद्यते पृच्छामि तवाचितये देवसखजदित्वमत्तर मनसा जगन्थ जेखविष्णुस्तरेखोपदेखवेष्टस्ते विषवं भुवनमाविवेशा अपि ते खुतरेखोपदेखवस्मि जेखविषवं भुवनमाविवेश सद्यः पर्जेमि पृथिवीमुदद्यामेकेनाङ्गे न दिवो अस्य पृष्ठं केखवन्तः पुरुख आविवेशकान्यन्तः पुरुखे अर्पितानि एतद् ब्रह्मन्नुपवलेहामासित्वा किग्गुसविन्नः प्रतिवोचासि यत्र पञ्चसवन्तः पुरुख आविवेशतान्यन्तः पुरुखे अर्पितानि एतत्वात्र प्रतिमन्वानो अस्मि न मायया भावस्युत्तरो मत कास्विदासीत् पूर्वचित्तिः किग्गुसविदासीत् बृहदवयः।
कास्विदासीत् पीलिपीला कास्विदासीत् पिशङ्गिला द्यौरासीत् पूर्वचित्तिर्षव आसीत् बृहदवयः अविरासीत् पीलिपीला रात्रिरासीत् पिशङ्गिला का ईमरे पिशङ्गिला का ईङ्कुरु पिशङ्गिला क ईमास्कन्दमरेखति क ईं पन्थां विसर्पति अजारे पिशङ्गिलाश्वावित्कुरु पिशङ्गिला श आस्कन्दमरेखति यहिः पन्थां विसर्पति कतियस्यपृष्ठाः कतियक्षराणि कति होमासः कतिधासमिद्धः जदनस्य तवा विदथा पृच्छमत्तरा कति होता ऋतुषो जजन्ति खड्गयबिष्ठाः शतमक्षराण्यशी तीरे होमाः समिधो हत्सरः जदनस्य ते विदथा प्रब्रवीमि सप्तहोता ऋतुषो जजन्ति को अस्य वेद भुवनस्य नाभिं को द्यावा पृथिवी अंतरिक्षं कः सूर्यस्य वेद बृहतो जनितरङ्को वेद चन्द्रमसन् जतो जाः वेदाहमस्य भुवनस्य नाभिं दद्या वा पृथिवी अंतरिक्षं वेद सूर्यस्य बृहतो जनित्रमथो वेद चन्द्रमसन् जतो जाः पृच्छामि त्वा परमन्तं पृथिव्याः पृच्छामि जतरभुवनस्य नाभिः पृच्छामि तवा वृषणो अश्वस्य रेतः पृच्छामि वाचः परमं व्योम इयं वेदिः परो अन्तः पृथिव्या अयं जतन्यो भुवनस्य नाभिः अयज्ञो सोमो वृषणो अश्वस्य रेतो ब्रह्मायं वाचः परमं व्योम सुभुः स्वयंभूः प्रथमोऽन्तर्महत्यर्णवे दधेह गर्भमृतवीर्यं जतो जातः प्रजापतिः होता जक्षत प्रजापतिगो सोमस्य महिम्नः जुखतां पिबतु सोमगो होतर्जज प्रजापतेन तव देतान्यन्यो विश्वारूपा निपरिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तुभ्ययज्ञस्या मपतयोरयीणाम् हरिः ओम ओम श्री वेद पुरुषार्पणमस्तु।